नमस्ते रुद्रभङ्गबहुतो सजिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः चादयिषः शिवतमा शिवम् बहोवते धनुः शिवाजरव्याजातपदयानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हम्ने च हरीयवे च नमो वृक्षेभ्यो हरिकेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय ॐ नमस्ते रुद्रभङ्गबहुतो सजिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः चादयिषः शिवतमा शिवम् बहोवते धनुः शिवाजरव्याजातपदयानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हम्ने च हरीयवे च नमो वृक्षेभ्यो हरिकेभ्यो नमः साराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय